परमात्मने नमः श्रीमद्भगवद्गीता अथ द्वादशोऽध्याय अर्जुन उवाच एवं सततयुक्ताये ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरम व्यक्तं तेषां के योगवित्तमाः श्री भगवानुवाच मय्यावेश्यमनो ये मान् नित्ययुक्ता उपासते श्रद्धया तेमे ते मे युक्ततमामताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च कूटस्थमचलन् ध्रुवं सन्नियं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता, अव्यक्ता हि गतिर्दुःखन् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्यस्य मत्पराः अनन्यैनैव योगेन मान्ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात्पार्थ मय्या वेशित मय्येव मन आधत्स्व मयि बुद्धिन्निवेशय निवसिष्यस निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोसि कर्तुम मध्योगमाश्रितः सर्वकर्मफलत्यागन तथा कुरु श्रेयो हि ज्ञानम् अभ्यासाज् ज्ञानात् वैशिष्यते ध्यानात् कर्म फलत्यागस् त्यागात् शान्तिरनन्तरम् अद्वेष्टात् सर्वभूतानां मैत्र करुण निर्मो निरहंकार सुखसुखक्ष संतत योगी यता दृढ़ निश्चय मैया मय्यार्पित मनोबुद्धिभक्त प्रिय द्विजते लोको लोकानो द्विजते चयः हर्षाम हर्ष भयो द्वे गैर हर्षाम हर्शा भयो द्वे गैर मुक्तो य सच प्रेम अनपेक्ष शुचिर दक्ष उदासीनो गतव्यथ सर्वारंभ परित्यागी यो मत भक्त समे यो न रुष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभपरित्यागी भक्तिमान्यः समर् समे प्रियः समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समःसङ्गविवर्जित तुल्यनिन्दास्तु तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर् भक्ति मान में प्रियो नरहा ये तु धर्म याम्रुत अमिदाई पर्युपासते श्रद्धा धान परमा भक्तास्ते तीव्र में प्रिया हा ओम तत्सदिते श्रीमद् भगवद् कीतासु उपनिषद्सु ब्रह्म विद्यायां योग भक्तियोगोनां द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु